नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अध षोडशोऽध्यायः। मैत्रेय उवाच इति ब्रुवाणं नृपतिं गायगामुनिचोदिताः तुष्टुवुस्तुष्टमनस तद्वागमर्दसेवया नालं वयं ते महिमानुवर्णने यो देववर्यो वदतारमायया वेनाङ्गजातस्य च पौरुषाणि ते वाचस्पतीनामपि बभ्रमूर्धियः अध्याप्यर्धारश्रवसप्रधोर्हरेः कलावतारस्य कदा मृदा धृताः यदोपदेशं मुनिभिः प्रचोदिताः श्लाघ्यानि कर्माणि वयं विदन्महि एष धर्मभृतं श्रेष्ठो लोकं धर्मेऽनुवर्तयन् गोप्ता च धर्मसेतूनां शास्ता तत्परिपन्थिनाम् एष वै लोकपालानां बिभर्त्येकस्तनौ तनुः काले काले यथा भागं लोकयोरुभयोर्हितं वसुकाल उपादत्ते काले चायं विमुञ्जति समसर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः तदीक्षत्यक्रमं वैन्य उपग्र्याक्रममातपिः भूतानां करुणः शश्वार्थ तानां क्षितिवृत्तिमान् देवे वर्षत्यसौ देवो नरदेव वपुर्हरिः कृच्छ्रप्राणा प्रजा ह्येष रक्षित्यञ्जसेन्द्रवद् अप्यायतः सौ लोकं वदनामृतमूर्तिना सानुरागवलोकेन विशद्दस्मितचारुणा अव्यक्तवर्त्मैष्य निगूढकार्यो गम्भीरवेद उपगुप्तवित्तक अनन्दमाहात्म्यगुणैकधामा पृथुप्रेचता इव संवृतात्मा दुरासदो दुर्विह आसन्नोऽपि विदूरवद् नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः अन्तर्बहिश्च भूतानां पश्यन् कर्माणि चारणैः उदासीन इवाध्यक्षो वायुरात्मेव देहिनां नादण्ड्यं दण्डयत्येष सुततात्मनद्विश्वामपि दण्डयत्यात्मजमपि दण्ड्यं धर्मपदे स्थितः अस्या प्रतिहतं चक्रं पृथो रामानसाचलतात् वर्तते भगवानर्को यावतपतिरोगो गणैः रञ्जयिष्यति यल्लोक मयमात्मभिचेष्टितैः अदामुबाहुराजानं मनोरञ्जककै प्रजाः दृढव्रतसत्यसन्धो ब्रह्मण्यो वृतसंसेवकः शरण्य सर्वभूतानां मानदो दीनवत्सलः मातृभक्तिः परस्त्रीषु पत्न्यामर्थ इवात्मनः प्रजासु पितृवत्सिद्धः किङ्करो ब्रह्मवादिनां देहिनामात्मवत्प्रेष्ठः सुहृदां नन्दिवर्धनः मुक्तसङ्गप्रसङ्गोऽयं दण्डपाणिरसाधुषु अयं तु साक्षात् भगवास्त्रधीशः कूटस्थ आत्मा कलयावतीर्णः यस्मिन् विद्यारचितं निरर्थकम् पश्यन्ति नानात्ममविप्रतीतम् अयं भुवो मण्डमोदयाद्रेर्गोप्तैकवीरो नरदेवनाथः आस्थाय चैत्रं रथमातचापः पर्यस्यते दक्षिणदो यथार्कः अस्मै नृपाला किल तत्र तत्र बलिं हरिष्यन्ति स लोकपालाः मस्यन्द एषं स्त्रिय आदिजराजं चक्रायुधं तदृश उद्धरन्त्यः अयं महीं गां दुदुहेधिराजः प्रजापतिर्वृत्तिकर प्रजानां यो लीलयाद्रीन् स्वशसरासकौड्या बिन्दन् समां गामगरोद्यदेन्द्रः विस्फुर्जयन्ना जगवं धनुस्वयं यदा चरत्क्ष्मामविहस्यमाजौ तदा निलील्युर्दिशि दिश्य सन्दो लाङ्गूदमुद्यम्य यदा मृगेन्द्रः एषोऽश्वमेधान् शतमाजरार सरस्वती प्रादुरभावि यत्र आहारशीद्यस्य हयं पुरेन्दः शतक्रतुश्चरमे वर्तमाने एष स्वसत्पोपवने समेत्य सनत्कुमारं भगवन्तमेघम् आराध्य भक्त्या लभतामलं तद् ज्ञानं यदो ब्रह्म परं विदन्ति
तत्र तत्र गिरस्तास्ता इति विश्रुतविक्रमः श्रोत्यत्यात्माश्रिता गादाः पृथु पृथु पराक्रमः दिशो विजित्या परिशुरुद्धचक्रः स्वतेजसोत्पाडितलोकशल्यः सुरासुरेन्द्रैरुपगीयमानः महानुभावो भविता प्रतिर्भुवः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे षोडशोऽध्यायः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते।